जय श्री कुल देवता। बसंत पंचमी के पावन अवसर पर जब माँ सरस्वती स्वयं श्वेत कमल पर विराजमान होकर साधक, विद्यार्थी और गृहस्थ के जीवन में ज्ञान, विवेक और वाणी की शुद्धि प्रदान करती है, तब सरस्वती कवच का श्रवण विशेष फलदायी माना गया है। यह कवच बुद्धि, स्मरण शक्ति, एकाग्रता और वाणी दोष से रक्षा करता है तथा अज्ञान, भय, भ्रम और मानसिक अशांति को शांत कर माँ सरस्वती की करुणामयी कृपा से जीवन को आलोकित करता है। श्रद्धा और विश्वास के साथ इस सरस्वती कवच का श्रवण करें और माँ शारदा से प्रार्थना करें कि वे आपके जीवन में विद्या, विवेक और सफलता का पथ प्रशस्त करें। श्री सरस्वती कवचम। शारदा शिरसि पातु वाग्देवी मुखे सदा, कंठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु, नेत्रे पातु कृपा दृष्ट्या श्रोत्रे पातु श्रुतिः सदा, जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती, बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा, अज्ञानतमसा नित्यं मां रक्षतु सरस्वती, हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्, पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु, चित्तं मे पातु सौम्येन भावेन परमेश्वरी, क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता, ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्, लेखने पठनकर्मेषु मां पातु च सरस्वती, विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी, विवादे भयशोकेषु धैर्यं ददातु शारदा, मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती, एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु, वाणी दोषान् विनाशाशु मधुरत्वं प्रयच्छतु, सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती, सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता, ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्, शारदा शिरसि पातु वाग्देवी मुखे सदा, कंठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु, नेत्रे पातु कृपा दृष्ट्या श्रोत्रे पातु श्रुतिः सदा, जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती, बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा, अज्ञानतमसा नित्यं मां रक्षतु सरस्वती, हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्, पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु, चित्तं मे पातु सौम्येन भावेन परमेश्वरी, क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता, ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्, लेखने पठनकर्मेषु मां पातु च सरस्वती, विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी, विवादे भयशोकेषु धैर्यं ददातु शारदा, मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा। कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा। जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा। कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा। जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा, कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा, जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा, अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्, पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी, क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्, लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी, विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती, एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाशाशु मधुरत्वं प्रयच्छतु, सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता, ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा, कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा, जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा, अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्, पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी, क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्, लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी, विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती, एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाशाशु मधुरत्वं प्रयच्छतु, सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता, ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा, कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा, जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा। कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा। जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा। कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा। जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा। कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा। जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। शारदा शिरसि पातु वाग्देवी मुखे सदा। कण्ठे मे पातु वाणी च हृदि बुद्धिं नियच्छतु। नेत्रे पातु कृपादृष्ट्या श्रोत्रे पातु श्रुतिः सदा। जिह्वां पातु महावाणी स्मृतिं पातु सरस्वती। बुद्धिं मे पातु सर्वत्र विवेकं पातु मे सदा। अज्ञानतमसा नित्यं मां रक्षतु सरस्वती। हस्तौ मे पातु शारदा कर्मसु स्थिरतां ददात्। पादौ पातु सदा देवी मार्गे धर्मे नियच्छतु। चित्तं मे पातु सौम्येन भावेन परमेश्वरी। क्रोधमोहमलान् सर्वान् नाशयेद्वागधिष्ठिता। ग्रन्थेषु बुद्धिदा देवी वाक्येषु स्पष्टतां ददात्। लेखने पठनकर्मेषु मां पातु च सरस्वती। विद्यास्थानेषु सर्वेषु मां रक्षतु कृपामयी। विवादे भयशोकेषु धैर्यं ददातु शारदा। मनसो भ्रमनाशाय स्थैर्यं पातु सरस्वती। एकाग्रतां प्रसादेन नित्यं मे सन्निधिं कुरु। वाणी दोषान् विनाश्याशु मधुरत्वं प्रयच्छतु। सत्यं हितं च वाक्यं मे सदा कुर्यात् सरस्वती। सर्वाङ्गेषु स्थितां नित्यं मां पातु वागधिष्ठिता। ज्ञानदीपं समुद्धृत्य अन्तःकरणे प्रकाशयेत्। श्री सरस्वती कवचं श्री सरस्वत्यार्पणमस्तु।